स्त्रीरत्नमतिचार्वङ्गी द्योतयन्ती दिशसृषाम् सा तु तिष्ठति दैत्येन्द्र ताम् भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजाश्वादीनि वैप्रभोम् त्रैलोक्ये तु समस्तानि साम्प्रतम् भान्ति ते गृहे ऐरावतः समानीतो गजरत्नम् पुरन्दरात् पारिजाततरुश्चायन् तथैवोच्चैश्रवाहयः विमानम् च तिष्ठति तेऽङ्गणे रत्नभूतमिहानितै यदासीद्वेधसोऽद्भुतम् निधिरेषपद्मसमानीतो धनेश्वरात् ददौ चाब्धिर्मालामम्लानपङ्कजाम् छत्रन्ते वारुणङ्गेः काञ्चनस्रावितिष्ठति यथायम्स्यन्दनवरो यः पुराऽसीत्प्रजापतेः मृत्योरुत्क्रान्तिदा नाम शक्तिरीशत्वयाहृताम् पाशाः सलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्धि जाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यमग्निशौच्ये च वाससि एवम् दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते